वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते हार्दिकं स्वागतम्। अधुना लघुशब्देन्दु शेखरस्य परिभाषा प्रकरणे विद्यमानस्य षष्ठीस्थाने योगा इति सूत्रस्य स्थाने अन्तरतमः इति सूत्रस्य च विषये व्याख्यानं प्रचलति। आदौ षष्ठीस्थाने योगा इति सूत्रस्य विषये चर्चा करिष्यते। तत्र व्याख्यानप्रसङ्गे मुख्याः विषयाः भवन्ति। सूत्रस्यार्थः, स्थाने योगा इति पदस्य व्युत्पत्तिः, उदुपधायागोः इत्यत्र षष्ठीस्थाने योगा इत्यस्य अप्रवृत्तिः, अनन्तरादीनां षष्ट्यर्थत्वाभावः, सूत्रस्य प्रयोजनं, स्थानशब्दार्थः, प्रसंगार्थे स्थानशब्दस्य प्रयोगे प्रमाणम्, आदेशेपि वर्णानां नित्यत्वप्रतिपादनम्। तत्र व्याख्यानप्रसङ्गे एते अष्टौ विषयाः विचारिताः भविष्यन्ति। तत्र षष्ठीस्थाने योगा इति परिभाषासूत्रं वर्तते। योगनियमार्था इयं परिभाषा। योगनियमः नाम सम्बन्धनियमः। सम्बन्धनियमः अर्थः प्रयोजनं यस्याः सा योगनियमार्थः। अनियमे नियमकारिणी परिभाषा। सामान्येन अर्थोपदेशस्य संशयस्थले परिभाषायाः प्रवृत्तिर्भवति। लौकिकदृष्टान्तोऽपि भाष्यकृता समुपस्थापितः। तद् यथा लोके कञ्चित् पृच्छति, ग्रामान्तरं गमिष्यामीति, पन्थानं मे भवान् उपदिशतु। स तस्मै आचष्टे, अमुस्मिन् अवकाशे हस्तदक्षिणा ग्रहीतव्यः। यः तत्र तिर्यक्रूपो भवति न तत्र सन्देह इति नासौ उपतिष्ठते। एवं शास्त्रेपि सन्देह नियमः भवति। विधिसूत्रेण अनियतादेशस्य प्राप्तौ परिभाषासूत्रं तत्र नियमयति। यथा इको यणचि इति सूत्रं वर्तते। अत्र इकः इति षष्ट्यन्तं पदं, परन्तु अत्र षष्ठीविभक्तेः सम्बन्धः नैव प्रदर्शितः। लोके एकशतं षष्ट्यर्थाः यावन्तो वासन्ति ते सर्वे षष्ट्याम् उच्चरितायां प्राप्नुवन्ति। इष्यते च व्याकरणे या षष्ठी सा स्थाने योगे नैव स्यात् इति भाष्येऽपि उक्तम्। इत्थं षष्ठीविभक्तेः अनेके अर्थाः सन्ति। यत्र षष्ठीविभक्तेः कोऽपि सम्बन्धः न प्राप्यते तत्र अनियतयोगा षष्ठी इति अस्माभिः उच्यते, परिकल्प्यते। तथा च षष्ट्याः सम्बन्धः स्थानेन साकं भवति। एवं च इको यणति इत्यत्र षष्ठीस्थानरूपसम्बन्धार्थिका भवति। अतः षष्ठीस्थाने योगा इति सूत्रम् आदेशविषये नियमं करोति। अधुना सूत्रार्थः विचार्यते। अत्र सूत्रे पदद्वयमस्ति। षष्ठी इति एकं पदं, स्थाने योगा इति अपरं पदम्। षष्ठी इति प्रथमान्तं पदं, स्थाने योगा इति समस्तपदम्। अत्र स्थानशब्दः भावसाधनः, स्थितिस्थानम् इति अर्थः।
अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बुद्ध्या इति सूत्रार्थः प्रतिपादितः सिद्धांत कौमुद्यां दीक्षितेन। अत्र अनिर्धारित शब्दः सूत्रे नास्ति, कथं वृतौ लिखितम् अस्ति इति आशंक्य परिभाषाणाम् अनियमे नियमकारिणीत्वात् अनिर्धारितः शब्दः प्रयुक्तः सिद्धांत कौमुद्याम् इति नागेशेन लघुशब्देन्दुशेखरे प्रतिपादितम्। अनिर्धारित शब्दस्य को अर्थः? न निर्धारितः नाम निश्चितः संबंध विशेष रूपः अर्थः यस्याः षष्ट्याः सा अनिर्धारित संबंध विशेषा। अत्र षष्ठी विभक्तेः स्थानम अर्थो न भवति, किंतु स्थान पदार्थ निरूपित स्थान्यादेश भाव रूपः संबंधो बुद्ध्यः। यदि स्थान रूपः संबंधः अस्माकम् अभीष्टः स्यात् तर्हि स्थानं योगः संबंधः तस्याः इति विग्रहे समानाधिकरण बहुब्रीहि समासे स्थानयोगा इति प्रयोक्तव्यं स्यात्। षष्ठीमात्रोच्चारणे संबंध विशेषस्य अनिश्चयदशायां स्थानपदम् अध्याहृत्य तन्निरूपित संबंधः षष्ठीवाच्यः। एवंच अनिर्धारित संबंध विशेष षष्ट्यंत पद घटिते सूत्रे स्थानपदम् उपतिष्ठते इति प्रकृत सूत्रस्य अर्थः निष्पन्नः। एवंच इकोजनचि इति सूत्रे इकः इति षष्ट्यन्तं पदं श्रुत्वा स्थाने पदं तत्र उपतिष्ठते। एवंच इकः स्थाने जन स्यात् अचि इत्यर्थः फलति। तदनन्तरं स्थाने योगा इति पदस्य का व्युत्पत्तिः भवति, कथम् अत्र समासः विहितः, एवं विषये विचारः करिष्यते। स्थाने योगादस्यः सा इति विग्रहे बहुव्रीहि समासे स्थाने योगा इति रूपं निष्पन्नम्। अत्र समासानन्तरं सुपधातु प्रातिपदिकयोः इति सूत्रेण सुपः लुक् प्राप्नोति। सुपः नाम स्थाने इत्यत्र सप्तमी विभक्ति एकवचन वर्तते, तत्र सप्तमी विभक्त्याः लुक् प्राप्नोति, परन्तु निपातनात् सप्तम्याः लुक् न भवति। एवंच स्थाने वाचकतया योगः संबंधः जस्याः सा स्थाने योगा इत्यर्थः संपन्नः। अथवा स्थानेन योगः यस्याः सा इति विग्रहे व्यधिकरण बहुव्रीहि समासे स्थाने योगः इति रूपं सिद्धं भवति। सुपधातु प्रातिपदिकयोः इति सूत्रेण तृतीयायाः ता विभक्तेः लुक् भवति, ततः निपातनात् इत्वं भवति। योगः नाम संबंधः, अत्र निरूपितत्वं तृतीया विभक्तेः अर्थः भवति। तथा च स्थान निरूपित संबंधः षष्ठीवाच्यः। अत्र निवर्त्य निवर्तक भावादि संबंधः स्वीक्रियते। स्थानं योगः यस्यः इति विग्रहे समानाधिकरण बहुव्रीहौ स्थानस्य एव संबंधत्वं स्यात्, एतत्तु न इष्यते। अतः अयं पक्षः न युक्तः इति नागेशस्य आशयः। तदनन्तरम् अत्र प्रश्नः आगच्छति, उदुपधया गोः इति सूत्रमस्ति, तत्र षष्ठीस्थाने योगा
इति सूत्रस्य प्रवृत्तिः भवति न वा इत्यस्मिन् विषये विचारः करिष्यते। उदुपधायाः गोः इति सूत्रेण गोः उपधयाः उत्विधीयते। अत्र सूत्रे गोः इति षष्ट्यन्तं पदं, परन्तु अत्र स्थाने पदं नोपतिष्ठते। अत्र उपधापदसन्निधानात् गोः अवयववाचकत्वं निश्चीयते। अतः अत्र सम्बन्धः निर्धारितः निश्चितः। यत्र अनिर्धारितसम्बन्धविशेषा षष्ठी वर्तते तत्रैव इदं सूत्रम् उपतिष्ठते। तेन उदुपधायाः गोः इत्यत्र स्थाने योगत्वं न सम्बध्यते, यतोहि अत्र अनिर्धारितसम्बन्धविशेषा षष्ठी नास्ति। अत्र सम्बन्धः निर्धारितः एव। तदनन्तरम् अनन्तरादीनां षष्ट्यर्थत्वम् अस्ति न वा इति विचारः विधीयते। अस्तेर्भुः इति सूत्रं वर्तते। अस्तेः भुः इति आदेशो भवति। अत्र सन्धिः भवति यत् अस्तेः स्थाने भूर्भवति अथवा अस्तेः अनन्तरे अथवा अस्तेः समीपे भूर्भवति। महाभाष्येपि शब्दस्यापि शब्देन अनन्तरादयो अभिसम्बन्धाः अस्तेर्भूर्भवति इति सन्देहः स्थाने अनन्तरे समीपे इति शङ्का कृता। एवं च सन्देहमात्रम् एतद् भवति। सर्वसन्देहेषु चेत् इदम् उपतिष्ठते व्याख्यानतो इति। स्थाने इति व्याख्यास्यामः इति समाहितम्। अनेन भाष्येण अनुमीयते यत् भाष्यकारस्य मते अनन्तरादीनां षष्ट्यर्थत्वम् अस्ति, परन्तु प्रौढमनोरमायां हलन्त्यम् इति सूत्रे अनन्तरादीनां षष्ट्यर्थत्वं नास्ति इति प्रतिपादितम्। शब्दरत्ने लघुशब्देन्दुशेखरेपि बहुत्र अनन्तरादीनां षष्ट्यर्थत्वं प्रत्याख्यातम्। यदि अनन्तरादीनां षष्ट्यर्थत्वं न स्वीकरिष्यते तर्हि भाष्यविरोधः स्यात् इति मनसि निधाय नागेशेन उक्तं यत् अस्तेः अनन्तरे इत्यादेः अपि अनन्तरादिनिरूपितसम्बन्धे इत्येवर्थः स्यात्। षष्ठीमात्र उच्चारणे स्थानपद अध्याहारः कर्तव्यः। अस्य अयम् आशयः यत् अस्तेः अनन्तरे इति अध्याहृत अनन्तरादिपदार्थनिरूपितसम्बन्धे षष्ठी इत्यर्थस्वीकारे भाष्यविरोधः न स्यात्। सम्बन्धमात्रस्य यदा निर्णयो भवितुं नार्हति तदा षष्ठीमात्रस्य उच्चारणे स्थानपदस्य अध्याहारो भवति इति नागेशेन समाहितम्। ततः षष्ठीस्थाने योगा इति सूत्रस्य प्रयोजनविषये विचारः प्रस्तूयते। लोके चैत्रस्य इत्युक्ते अर्थाः यौनाः मौखाः स्रवाश्च सम्बन्धाः उपतिष्ठन्ते। अर्थः नाम स्वस्वामित्वादयः, यौनाः नाम पितृत्वादयः, मौखाः गुरुशिष्यादिभावाः, स्रवाः ऋतिक्त्वादयः। अर्थात् चैत्रस्य इत्युक्ते चैत्रस्य भृत्यः अथवा चैत्रस्य पुत्रः अथवा चैत्रस्य शिष्यः अथवा चैत्रस्य पुरोहितः इति उक्ते एकः एव अवतिष्ठते।
अन्ये च निवर्तन्ते। एवं च शास्त्रे इकः इति उक्ते आनन्तर्यं सामीप्यम अवयव अवयवी भावः स्थान्यादेश भावः इत्यादयः सम्बन्धाः उपतिष्ठन्ते। तत्र यदि किमपि प्रतिबन्धकं नास्ति तर्हि स्थान प्रतियोगिक संबंध एव षष्ट्यर्थ इति षष्ठी स्थाने योगा सूत्रेण निश्चीयते। अत्र सूत्रे स्थानपदं वर्तते। स्थानपदस्य कः अर्थः इति विचारः प्रस्तूयते। केषाञ्चित् मते स्थानशब्दस्य अर्थः भवति अर्थः तिष्ठन्ति अस्मिन् शब्दः इति स्थानम्। अर्थे च शब्दः तिष्ठति। लोके स्थानशब्दः आधारवाची भवति। तज्जथा शिवस्थानं कैलासः विष्णुस्थानं वैकुण्ठः इति वाक्ये स्थानशब्दः वर्तते। एवं च इको यणति इत्यादौ इक् पदार्थस्य षष्ट्याः स्थानार्थकत्वे प्रकृत्यर्थस्य तत्र निरूपकत्वेन अभेदेन वा अन्वयो भवति। तथा च इक् अधिकरणे यण् स्यात् अथवा इक् अधिकरणकः यण् स्यात् इति अर्थः स्यात्। अतः इकः निवृत्ति स्यात्। अतएव स्थानञ्च प्रसंगः इति सिद्धान्तकौमुद्याम् उक्तम्। स्थाने शब्दः भावे अर्थे ल्युट् प्रत्ययान्तः। अत्र सूत्रे स्थान शब्दः प्रसंगवाची। प्रसंगः नाम प्राप्तिः। प्राप्तिश्च अत्र आहार्य ज्ञान रूपा। बाध्य समकालिक इच्छाजन्यम ज्ञानम आहार्यम। इच्छाजन्यम ज्ञानम च बाध्यम नापि बाधकम दध्यानय इति प्रयोग विद्यते। अत्र प्रक्रिया निर्वाहाय दधियानय इति कल्पना मात्रम आहार्य ज्ञानम। तथा च इकः प्रसंगे आहार्य ज्ञाने सति यण् घटित ज्ञानम स्यातिति सूत्रेण ज्ञायते। ततः प्रसंगार्थे स्थान शब्दस्य प्रयोगे किं प्रमाणम्? यदि षष्ठी स्थाने योगा इति सूत्रे स्थान शब्दः प्रसंगार्थः इति व्याख्याकारैः प्रतिपादितं तर्हि अत्रार्थे प्रमाणम् अस्ति न वा इति विचारः करिष्यते। लोके प्रसंगार्थे स्थान शब्दस्य प्रयोगः न दृष्टः। अतः एतादृशः अर्थः कथं कल्पितः इति शंकायाः समाधानं स्वयं नागेशः करोति। तद् यथा क्वचित् अभिचारिष्टौ दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति नियमो अस्ति। दर्भः नाम कुशाः, शराः स्थूलतृणविशेषाः, प्रस्तरः मुष्टिविशेषः। अत्र वाक्ये स्थान शब्दस्य प्रसंगः इति अर्थः। एवञ्च यथा शरैः दर्भाः निवर्त्यन्ते तथैव इको जणचि इत्यादौ अपि यणादिभिः इगादयो निवर्त्यन्ते। अतएव स्थान शब्दस्य प्रसंगार्थः शास्त्रकारैः कल्पितः। यदि अत्र इकः स्थाने यण् आदेशः भवति तर्हि वर्णानां नित्यत्वहानिः स्यात् इति शंका जागर्ति। वैयाकरणानां मते
वर्णाः नित्याः भवन्ति। नित्यस्य वर्णस्य स्थाने अन्येषां वर्णानाम् आदेशः कथं भवति? आदेशस्तु शत्रुवत् भवति। अतएव अत्र नागेशेन वर्णानां नित्यत्व प्रतिपादनं कृतम्। यः प्रसक्तः निवर्तते स स्थानी इति व्यवह्रियते। यो निवर्तयते स आदेश इति कथ्यते। अर्थबोधनार्थं शब्दस्य प्रयोगो भवति। सति संभवे अर्थविशिष्टस्य शब्दस्य प्राप्तिः ग्राह्या। इको यणचित्यत्र अच निरूपित व्यवहित पूर्वत्व विशिष्टस्य इक् घटितस्य प्रयोग प्रसंगे यण घटितस्य अर्थबोधकस्य प्रयोगः इत्यर्थः स्वीकरणीयः। यदि ईकारस्य स्थाने यकारस्य आदेशो भवति इत्यर्थः स्यात् तर्हि वर्णस्य अनित्यत्वम् आपद्येत। एवं च एरुः इति सूत्रेण ईकार घटित तकारस्य स्थाने ऊकार घटित तकारस्य प्रयोगः भवति इत्यर्थः कल्पनीयः स्यात्। अथवा ईकार बुद्धि प्रसंगे यकार बुद्धि कर्तव्या। अनेन बुद्धेः विपर्यासः भवति न तु शब्दस्य। इत्थं शब्दस्य नित्यता हानिः न स्यात्। केवलं वर्ण बुद्धिः नश्यति परन्तु वर्णः न नश्यति इति सिद्धान्तः प्रदर्शितः नागेशेन। अतएव अनेन क्रमेण वर्णस्य नित्यता हानिः न भवति। अत्रार्थे कार्य विपरिणामात् वा इति वार्तिकं प्रमाणम्। अत्र वार्तिके कार्य शब्दस्य अर्थो भवति बुद्धिः। आदेशपक्षे शब्दस्य अनित्यत्वं रेखागवय न्यायेन समाधेयम् इति विषमपदविवृतिकारेण समाहितम्। अनेन प्रकारेण षष्ठीस्थाने योगा इति सूत्रस्य व्याख्यानं कृतम्। अधुना व्याख्यानस्य यः सारांशः यः सिद्धान्तः तं सिद्धान्तम् अत्र उपस्थापयामि। षष्ठीस्थाने योगा इति परिभाषासूत्रम्। षष्ठीस्थाने योगा इति सूत्रेण आदेशविषये नियमः कृतः। एकशतं षष्ट्यर्थाः ततोपि अधिकं वा इति महाभाष्यकारेण उक्तम् अस्ति। अनिर्धारित संबंध विशेष षष्ट्यन्तपदघटिते सूत्रे स्थाने इति पदम् उपतिष्ठते। न निर्धारितः निश्चितः संबंध विशेष रूपार्थः यस्याः षष्ट्याः सा अनिर्धारित संबंध विशेषा। स्थाने योगः यस्याः सा स्थाने योगा। अत्र निपातनात् सप्तम्याः अलुक् भवति। अथवा स्थानेन योगः यस्याः सा स्थाने योगा। अत्र निपातनात् एत्वम्। उदुपधायाः गोः इत्यत्र स्थाने पदं नोपतिष्ठते। उपधा सन्निधानात् अवयववाचकत्वं तत्र निश्चीयते। अनन्तरादीनां षष्ट्यर्थं नास्ति ते नागेशेन प्रतिपादितम्। अत्र सूत्रे स्थान शब्दस्य अर्थो भवति प्रसंगः। प्रसंगः नाम प्राप्तिः। स्था धातुः भावे अर्थे ल्युट् प्रत्यये स्थानपदं निष्पन्नम्। दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यत्र प्रसंगार्थे स्थान शब्दस्य प्रयोगो दृश्यते। आदेशेपि शब्दस्य नित्यता हानिः न भवति। केवलं बुद्धेः विपर्यासो भवति
न तु शब्दस्य तत्र ईकार बुद्धि प्रसंगे यकार बुद्धि ही कर्तव्या इति सम। षष्ठी स्थाने योगा इति सूत्रस्य विषये व्याख्यानं जातम्। अधुना स्थाने अंतरतमः इति सूत्रस्य विषये चर्चा करिष्यते। आदौ के मुख्याः अंशाः सन्ति तेषाम् उपस्थापनं क्रियते। सूत्रार्थः प्रसंगे सति सदृशतमः इत्यस्य तात्पर्य प्रतिपादनं विधिसूत्रेण सह अंतरतम परिभाषायाः अन्वय प्रकारः गंगोदकम् इत्यत्र त्रिमात्र व्यावृत्ति उपायः तमपग्रहणस्य प्रयोजनं स्थाने अंतरतमे इति सप्तम्यंत पाठे दोष प्रदर्शनम स्थाने अंतरतम इति प्रथमांत पाठस्य निर्दिष्टत्व कल्पनम सादृश्य नियामकत्व निरूपणम यत्र अनेक विधमांतर्यम इति परिभाषायाः मूलम परिभाषायाः प्रयोजनम एते विषयाः तत्र विचार्यन्ते। अष्टाध्याय्यं स्वविरचितानां सूत्राणां नियमनाय सूत्रेषु संदिग्धार्थत्ववारणाय केचन नियमाः प्रकल्पिताः पाणिनिना। तानि संदेहनिवर्तकानि नियमबोधकानि वाक्यानि परिभाषासूत्राणि उच्यन्ते। स्थाने अंतरतमः इति परिभाषासूत्रम् उरणरपरः स्थाने अंतरतमः इत्यादीनि नियमकारकाणि संदेहनिवारणानि परिभाषासूत्राणि विद्यन्ते। एकस्य स्थानिनः अनेके आदेशाः प्राप्नुवन्ति यथा इको जणचि इत्यादौ। अत्र ईकारस्य स्थाने य व र ल इति चतुर्णां वर्णानां प्राप्तिर्भवति। तत्र प्राप्तानां मध्ये यः सदृशोतमः स एव आदेशो भवति इति अनेन सूत्रेण नियमः कृतः। अतएव आदेश नियमार्था यं परिभाषा भवति। आदेशस्तु स्थानिनं निर्वर्त्य तस्य स्थाने विधीयते। अतः शत्रुवत् आदेशाः भवन्ति। अस्य सूत्रस्य अर्थः प्रतिपाद्यते अधुना। इदं परिभाषासूत्रं भवति। अस्मिन् सूत्रे पदद्वयं वर्तते। स्थाने इति सप्तम्यन्तं पदम्, अंतरतमः इति प्रथमान्तं पदम्। षष्ठीस्थाने योगा इति सूत्रात् षष्ठीपदम् अनुवर्तते। अस्य सूत्रस्य स्थानपदार्थेन साकम् अनुवृत्तस्य षष्ठीपदस्य सम्बन्धो अस्ति। अतः यत्र स्थानपदार्थ निरूपित संबंधार्थबोधिका षष्ठी तत्र सूत्रे अंतरतम पदम् उपतिष्ठते इति अर्थः संजातः। अतएव नागेशेन उक्तं यत् यत्र स्थानषष्ठी तत्र इदम् उपतिष्ठते। विधिसूत्रेण साकम् अस्य समुदायस्य सूत्रस्य अन्वयो न भवति। केवलं विधिसूत्रेण सह अस्य पदैकवाक्यतया अन्वयो भवति। एवं च स्थाने अंतरतम परिभाषया उपस्थापितेन अंतरतमेन साकं विधिसूत्रस्य वाक्यार्थः संपन्नः। अतः अंतरतमत्वेन भिन्नानाम् आदेशानां व्यावृतिः भवति।
अत्र स्थान शब्दः प्रसंगार्थः अतिशयेन अंतरः अंतरतमः अतिशायने तमप-इष्टनौ इति सूत्रेण तमप प्रत्ययः विधीयते। अंतरतमः नाम सदृशतमः। अतएव सिद्धान्तकौमुद्यां लिखितं लिखितेन यत् प्रसंगे सति सदृशतमः आदेशः स्यात् इति। यद्यपि अंतरशब्दस्य सदृशो अर्थः कोशेनोक्तः तथापि भस्यादि प्रामाण्यात् सदृशार्थकः अंतरशब्दः स्वीक्रियते। प्रसंगे सति सदृशतमः इति वाक्यस्य किं तात्पर्यम् अस्ति, अस्मिन् विषये विचारः प्रस्तूयते। यदि अत्र स्थानशब्दः प्रसंगार्थः स्यात् तर्हि एकस्य स्थाने अनेकेषाम् आदेशानां प्रसंगे प्राप्तौ अंतरतमः प्राप्तानां मध्ये यः सदृशतमः स एव आदेशो भवति इति सूत्रार्थः स्यात्। परन्तु अत्र पक्षे यथा प्राप्तम् आदेशान् विधाय तदनन्तरं सदृशतम परिभाषा प्रवृत्त्या अंतरतमानाम् आदेशानां विधानं भवति इति उच्यते। तर्हि भुक्तवन्तं प्रति मा भुक्तः इति न्यायेन अंतरतम परिभाषया विधीयमानः नियमः व्यर्थः स्यात्। अतः सिद्धान्तकौमुद्यां प्रसंगे सति सदृशतमः इति फलितार्थकथनपरमेव प्राप्यमाणानाम् आदेशानां मध्ये यः अंतरतमः स एव भवति, न तु येषां केषांचित् आदेशानां मध्ये यः अंतरतमः स भवति इति अर्थः। तत्र स्थाने अंतरतमः इति परिभाषासूत्रमस्ति। विधिसूत्रेण साकम् अस्य परिभाषासूत्रस्य कथम् अन्वयः भवति इत्यस्मिन् विषये विचारः प्रस्तूयते। स्थितिः स्थानम् इति व्युत्पत्त्या भावे अर्थे लुट् प्रत्यये स्थान शब्दः निष्पन्नः। तत्र स्थाने इत्यस्याः स्थितौ सत्याम् अंतरतमः आदेशः इति वाक्यैकवाक्यतया अन्वयो न युक्तः। अस्मिन् पक्षे भुक्तवन्तम् इति न्यायविरोधः स्यात्। यथा कृतभोजनं कमपि कश्चित् प्रतिषेधेत् मा भोजनं कार्षेः इति तत्र निषेधः व्यर्थः एव। तथैव कार्ये याति कार्ये संपन्ने नियमस्य वैर्थ्यं स्यात्। अतः विहितानां नियमः इति कार्यविधान अनन्तरम् अनेन नियमव्यावृतौ न्यायविरोधः दर्शितः। अतएव वाक्यैकवाक्यतया अन्वयः नैव समीचीनः। पदैकवाक्यतया अन्वयस्वीकारे तु विधिसूत्रस्य वाक्यार्थबोधसमये अंतरपदम् उपतिष्ठते। यथा इको जणचि इत्यत्र इकस्थाने अंतरतमः जनादेशः स्यात् इति सूत्रार्थः सम्पन्नः। अतः भुक्तवन्तन्यायस्य विरोधः न भवति। गंगोदकमित्यत्र त्रिमात्रव्यावृतिः कथं स्यात् इत्यस्मिन् विषयेपि लघुशब्देन्दुशेखरे
नागेशेन विचारः उपस्थापितः। विहितानां नियमः इति पक्षः नागेशेन प्रत्याख्यातः, परन्तु उरणरपरः इत्यत्र उः स्थाने प्रसज्यमानः एव रपरो भवति इत्यर्थः प्रदर्शितः। एवं च स्थाने अन्तरतमः इत्यस्य प्रसज्यमानः आदेशः अन्तरोतम भवति इत्यर्थः अस्तु वाक्यैकवाक्यतया अन्वयो भवतु इति शंका उदेति। वस्तुतः अस्मिन् पक्षे गंगोदकम् इत्यत्र प्लुत उकारः प्रसज्येत। प्रसज्यमानः आदेशः अन्तरतमः भविष्यति इत्यर्थ स्वीकारे यथा स्वतन्तः विधि भवति तथैव गंगा उदकम् इत्यत्र संधिकृते आकारस्य उकारस्य च द्वयोः त्रैमात्रिकत्वात् आकार उकारयोः स्थाने ययमानः गुणः सदृशोत्तमत्वात् त्रिमात्र विशिष्टस्य प्लुत औकारस्य गुणः स्यात्। आद्गुणः इति विधिसूत्रेण सह पदैकवाक्यतया अन्वयेतु प्राप्यमानानाम् आदेशानां मध्ये यः अन्तरतमः स एव प्राप्नुयात्। वस्तुतः त्रैमात्रिकस्य प्लुतस्य गुणसंज्ञा न भवति। केवलं दीर्घस्य एकारस्य दीर्घस्य उकारस्य गुणसंज्ञा भवति। अतः गंगोदकम् इत्यादौ प्लुतस्य गुणस्यापत्तिरेव न स्यात्। स्थाने अन्तरतमः इति सूत्रे तमपग्रहणं कृतं सूत्रकारेण पाणिनिना। तमपग्रहणस्य किं प्रयोजनम् अस्ति इत्यस्मिन् विषयेपि नागेशेन विचारः विहितः। स्थाने अन्तरतमः इति सूत्रे अन्तरतम पदं वर्तते। अतिसहित अन्तरः अन्तरतमः। अत्र तम प्रत्ययो विहितः। न्यूनधर्मेण सदृशापेक्षया अधिकधर्मेण सदृशः सदृशतमः इति कथ्यते। सूत्रे तमपदेन अनेकविधमान्तर्यं बोध्यते। अनेकविधान्तर्यस्य ज्ञापनमेव तमपग्रहणस्य प्रयोजनम्। वाग्घरी इति रूपसिद्धि एव तमपग्रहणस्य फलम् इति नागेशेन समाहितम्। अत्र वाग्घरी इति उदाहरणं नागेशेन प्रदत्तम्। वाक् हरिः इत्यत्र झयोहुन्यतरस्याम् इति सूत्रेण पूर्वसवर्णो भवति। अत्र स्थानीभूतः हकारः स च घोष नाद संवार महाप्राणाख्य यत्न चतुष्टयवान् भवति। तस्य वर्गस्य प्रथम तृतीय पंचम वर्णाः क ग वकाराः अल्प प्राणत्वात् न सवर्णाः भवन्ति। तत्र खकारः महाप्राणः घकारोपि महाप्राणः, परन्तु द्वितीयस्य खकारस्य अघोष श्वास विवारजत्नकत्वात् खकारो न भवति। चतुर्थस्तु यः घकारः घोष नाद संवार महाप्राणवान् भवति। अतएव स एव घकारो हकारस्य सवर्णो भवति। अत्र खकारस्य अपेक्षया घकारस्य प्रजत्नद्वयसाव्येन सदृशतमत्वात् हकारस्य स्थाने
घकारादेशो भवति। अत्र प्रश्नः आगच्छति, स्थाने अन्तरतमे इति सप्तम्यन्तपाठः अङ्गीकर्तव्यः अथवा स्थाने अन्तरतमः इति प्रथमान्तपाठः स्वीकरणीयः। अस्मिन् विचारप्रसङ्गे सप्तम्यन्तपाठस्य दोषयुक्तत्वं नागेशेन प्रदर्शितम्। अष्टाध्याय्यां सूत्राणि संहितारूपेण पठितानि अर्थात् अविभक्तानि पठितानि। स्थाने अन्तरतमः उरणरपरः इति क्रमेण सूत्राणि पठितानि तथा च स्थाने अन्तरतमे उरणरपरः अथवा स्थाने अन्तरतमः उरणरपरः इति एवं उभयविधः सन्धिविच्छेदः कल्पयितुं शक्यते। अतः सप्तम्यन्तपाठः कल्पनीयः अथवा प्रथमान्तपाठः इति सन्देहो जायते। सप्तम्यन्तपाठे अन्तरतमे इत्यत्र एकारस्य अयादेशे लोपस्साकल्यस्य इति सूत्रेण यकारस्य लोपे स्थाने अन्तरतम इति भवति। प्रथमान्तपाठे तु अन्तरतमः इत्यत्र भोभग इति सूत्रेण यकारस्य लोपे च स्थाने अन्तरतम इति। स्थाने अन्तरतम उरणरपरः इति पाठः उभयस्मिन्नपि पक्षे सम्भवति। अतः कीदृशः पाठः समीचीनः इति प्रश्नः आयाति। सप्तम्यन्तपाठे अन्तरतमे इति पदं स्थाने इत्यस्य विशेषणं भवति। यतोहि अन्तरतमे इति सप्तम्यन्तं पदं स्थाने इत्यपि सप्तम्यन्तं पदं तथा च अन्तरतमे स्थानिनि आदेशः इति अर्थः सम्पन्नः। एवं च प्राप्यमाणानां स्थानीनां मध्ये अन्तरतमे स्थानिनि आदेशः स्यात्। तेन अन्तरतमाः स्थानिनः निवृत्यन्ते। परन्तु अन्तरतमानाम् आदेशानां निवृत्तिः न स्यात्। तथा सति ह्रस्वे इकारे मात्राद्वय न्यूनकालत्वरूपेण अन्तरतम्येन यण् विधानं स्यात्। दीर्घे इकारेण यण् विधानं न प्राप्नोति। अतः शुद्धि उपस्य इत्यादौ संधि कृते दीर्घस्य इकारस्य स्थाने यणादेशो न सिद्ध्यति। अतः सप्तम्यन्तपाठः भाष्ये दूषितः, भाष्ये प्रत्याख्यातः। अतएव नागेशेनापि सप्तम्यन्तपाठः न स्वीकृतः। यदि सप्तम्यन्तपाठः दोषयुक्तः तर्हि स्थाने अन्तरतमः इति प्रथमान्तपाठस्य निर्दिष्टत्वम् अस्ति न वा इति विचारः करिष्यते। प्रथमान्तपाठे अन्तरतमः इत्यस्य प्रथमान्ततया अभेदेन आदेशे अन्वयो भवति। तथा च स्थानिनि प्राप्यमाणानाम् आदेशानां मध्ये यो अन्तरतमः आदेशः स भविष्यति। एवं च अनन्तरतमानाम् आदेशानां निवृत्तिः स्यात्। स्थानी अन्तरतमो भवतु अनन्तरतमो वा भवतु, किन्तु सर्वे इक्पदेन संगृहीताः भवन्ति। यण्पदेन तु अन्तरतमा एव आदेशाः विधीयन्ते। अतः प्रथमान्तपाठे अन्तरतमा आदेशाः वारिताः। अतएव प्रथमान्तपाठः युक्तः। अत्र कथं सादृश्य नियामकत्वम् अस्ति
केन प्रकारेण सादृश्य नियामकत्वं निरूप्यते एवं विषये नागेशेन विचारः कृतः। यथा देवदत्त सदृशं मैत्रः इति उक्तौ केन धर्मेण सदृश इति आकांक्षा जायते तथैव स्थानी सदृश आदेशो भवति इत्यत्रापि सादृश नियामक धर्म विषयिणी आकांक्षा उदेति। सादृश्यं च अत्र स्थान गुण प्रमाणकृतम् इति भाष्यात् लभ्यते। स्थानम नाम तल्वादि उच्चारण स्थानम, अर्थ प्रमाणम नाम मात्रा, गुणः नाम बाह्य प्रदत्त। अत्र चत्वारि सादृश्यानि प्रदत्तानि आन्तर्य विषये तेषां चतुर्णाम् उदाहरणं प्रस्तूयते। स्थानतः आन्तर्यस्य उदाहरणं भवति इको यणचि इति। दधि अत्र, दधि अत्र इत्यत्र संधिकार्ये कृते इको यणचि इति सूत्रेण इकस्थाने यणादेशो भवति। ईकारस्य उच्चारणस्थानं तालु, यकारस्यापि उच्चारणस्थानं तालु। अतः तालुस्थानिनः इकारस्य तालुस्थानी यकारः भवति। तेन दध्यत्र इति रूपं सिद्ध्यति। तदनन्तरं द्वितीयम् आन्तर्यं भवति अर्थकृत आन्तर्यम्। अर्थकृत आन्तर्यस्य उदाहरणं भवति तृजत्क्रोष्टुः इति। अत्र क्रोष्टु शब्दः तृजन्त शब्दरूपं लभते इति अर्थे शृगालवाचकत्वेन वर्णतुल्येन च सदृशतमः क्रोष्टु शब्दः एव क्रोष्टु शब्दस्य स्थाने आदेशो भवति। क्रोष्टु शब्दस्य च समानो अर्थः वर्तते। समानार्थकत्वेन उभयोः सादृश्यं वर्तते। अतः तृजवत् क्रोष्टुः इति सूत्रेण तृजवत् अतिदेशात् क्रोष्टु शब्द स्वरूपातिदेशः स्यात्। यत्र स्थानषष्ठी तत्रैव अंतरतम परिभाषा प्रवर्तते। परंतु तृजवत् क्रोष्टुः इति सूत्रे क्रोष्टु शब्दः न षष्ट्यन्तः किंतु प्रथमान्तः एवं च स्थानषष्ट्यभावात् स्थान्यादेशभावः एव नास्ति। अतः स्थानीयन्तरतमः इति सूत्रस्य प्रवृत्तिर्भवति इति शंका उदेति। वस्तुतः रूपातिदेशस्थले अगत्य स्थानषष्ठी स्वीक्रियते। अर्थात् वत्शब्दं विहाय स्थान्यादेशभावं स्वीकृत्य क्रोष्टु शब्दस्य स्थाने तृजवत् क्रोष्टु शब्दोपदेश इत्यर्थः करणीयः। गुणकृतस्य आन्तर्यस्य उदाहरणं भवति अदोषोषे दादोर्दोमः। अत्र अदौ इति स्थिते अदोषोषे दादोर्दोमः इति सूत्रेण दकारस्य मकारः भवति, अकारस्य उकारादेशः भवति। अतएव अत्र मात्राकृत सादृश्यात् उकारादेशः भवति। अमूया इत्यत्र अपि ह्रस्व उकारादेशः भवति। अर्थात् ह्रस्वस्य स्थाने उकार ह्रस्वः, दीर्घस्य स्थाने दीर्घ उकारः अदोषोषे इति सूत्रेण विधीयते। तत्र गुणकृतस्य आन्तर्यस्य उदाहरणं प्रस्तूयते।
गुणकृतम् इत्यनेन बाह्यप्रयत्नकृत आन्तर्यं गृह्यते। उदाहरणं यथा वाग्हरिः इति। वाग्हरिः इत्यत्र झयोऽन्यतरस्यामिति सूत्रेण हकारस्य स्थाने पूर्वसवर्णादेशो भवति। तत्र घोषवत् नादवतः महाप्राणस्य तादृशः वर्गचतुर्थघकारः एवादेशो भवति। प्रमाणकृत अन्तर्यस्य उदाहरणम् अदोषोषेदादुर्दोमः इति सूत्रम्। प्रमाणं मात्राकालः तत्प्रयुक्तमान्तर्यं प्रमाणकृतम्। अमु इत्यत्र अदौ इति स्थिते अदसो इत्यादिना सूत्रेण दात्परस्य औकारस्य दीर्घत्वात् त्रिमात्रिकः दीर्घः उकारः स्यात्। अमुया इत्यत्र अदया इति स्थिते दात्परस्य मात्राद्वय न्यूनकालिकस्य ह्रस्वस्य कारस्य तथाभूतः ह्रस्व एव उकारः स्यात्। अर्थात ह्रस्वस्य स्थाने उकारः ह्रस्वः, दीर्घस्य स्थाने दीर्घः उकारः अदोषोषेदादुर्दोमः इति सूत्रेण विधीयते। यत्र अनेकविधम् आन्तर्यं तत्र स्थानतः आन्तर्यम् इति परिभाषा वर्तते। अस्याः परिभाषायाः किं मूलम् इति विषये नागेशः विचारम् उपस्थापयति। षष्ठीस्थाने योगा इति सूत्रात् एकदेशे स्वरितत्वप्रतिज्ञया स्थाने पदस्य स्थाने अन्तरतमः इति सूत्रम् अनुवर्तते। तस्य अनुवृत्तस्य स्थाने इत्यस्य प्रसंगे इत्यर्थः। स्थाने इत्यनुवर्तमाने पुनः स्थाने अन्तरतमः सूत्रे स्थानग्रहणं यत्र अनेकविधम् आन्तर्यं तत्र स्थानतः आन्तर्यवलीयः इति परिभाषां ज्ञापयति। स्थाने अन्तरतमः सूत्रघटकं स्थाने पदं तृतीयान्तेन विपरिणम्यते। वाक्यभेदेन अन्वयो विधेयः। अन्तरतमः इति एकं वाक्यं, स्थाने इति अपरं वाक्यं, पूर्वस्मिन् वाक्ये स्थाने इति अनुवर्त्य प्रसंगे सति सदृशतमः आदेशो भवति इत्यर्थः। द्वितीये च स्थाने इति वाक्ये स्थानेन इति अनुवृत्तिपदेन अन्वयो भवति। ततः प्रसंगे सति स्थानेन स्थानघटितधर्मेण सदृशतम इति अर्थः। तथा च प्रथमवाक्येन एव कार्यनिर्वाहे द्वितीयवाक्यं व्यर्थं सत् ज्ञापयति यत् सति संभवे स्थानेनैव सदृशतमः इति। अर्थात अनेकविधेषु सादृश्येषु स्थानकृतं सादृश्यं बलवत् भवति इति परिभाषा स्वीकृता। तत्र स्थानकृत अर्थकृत गुणकृत प्रमाणकृतेषु चतुर्विधेषु आन्तर्येषु स्थानकृतम् आन्तर्यं सर्वेभ्यो बलवत् भवति। अन्तिमे परिभाषायाः प्रयोजनं प्रस्तूयते। चेता इत्यत्र ची धातोः तृच् प्रत्यय सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणो विधीयते। तत्र ईकारस्य गुणे प्रमाणतः अन्तर्यात् ह्रस्वस्य ईकारस्य ह्रस्वः अकारः प्राप्नोति। एवं च स्थानतः अन्तर्यात् तालुस्थानिकस्य ईकारस्य तालुस्थानिकः यकारादेशः भवति। अर्थात अनया परिभाषया स्थानकृतस्य आन्तर्यस्य बलवत्वात् ईकारस्य स्थाने एकारादेशो भवति। एवं च चेता इति रूपं सिद्ध्यते। इत्थं स्थाने अन्तरतम इति सूत्रस्य
व्याख्यानं समाप्तम्। अधुना व्याख्यानस्य यः सारांशः तस्य सारांशस्य उपस्थापनं क्रियते। स्थाने अन्तरतमः इति परिभाषासूत्रम्। आदेशनियमार्था यं परिभाषा। यत्र स्थानषष्ठी तत्र अन्तरतमम् इति पदम् उपदिष्टते। स्थानशब्दः प्रसंगार्थः। अतिसहितः अन्तरः अन्तरतमः नाम सदृशतमः। प्राप्यमानानाम् आदेशानां मध्ये यो अन्तरतमः स एव भवति इति सूत्रार्थः निष्पन्नः। विधिसूत्रेण साकं पदैकवाक्यतया अस्याः परिभाषायाः अन्वयः विधीयते। वाक्यैकवाक्यतया अन्वयस्वीकारे भुक्तवन्तं प्रति मा भुक्तः इति न्यायस्य विरोधः स्यात्। विहितानां नियमः इति स्वीकारे गङ्गोदकमित्यत्र त्रैमात्रिकः प्लुताकारः स्यात्। अतएव अयं पक्षः न स्वीकरणीयः। तमपग्रहणस्य प्रयोजनं भवति बग्घरिः इति रूपसिद्धिः। अत्र खकारस्य अपेक्षया घकारस्य प्रयत्नद्वयसाम्येन सदृशतमत्वात् हकारस्य स्थाने घकारादेशः विधीयते। स्थाने अन्तरतमः इति प्रथमान्तपाठः समीचीनः। स्थाने अन्तरतमे इति सप्तम्यन्तपाठे शुद्धि उपास्य इत्यत्र संधिकृते दीर्घ इकारस्य स्थाने यणादेशः न स्यात्। स्थान अर्थ गुण प्रमाणादिभेदेन सादृश्यं चतुर्विधं। चतुर्विधेषु आन्तर्येषु स्थानकृतम् आन्तर्यं बलवत् भवति इति सम्।